स्मृतापि तरुणातपं करुणया हरन्ती नृणाम् अभङ्गुरतनुत्विषां बलयिता शतैर्विद्युतां कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। रसगंगाधरे रसस्वरूप विषयकम चतुर्थम मतम यत् वर्तते तेन मतेन संबद्धस्य ग्रंथांशस्य विचारः इदानीं भवति। गतदिने प्रतिपादितं यत् अस्मिन् मते रत्यादिः रसपदेन न उच्यते अपितु रत्यादेः बोधः रसपदेन उच्यते। अयं बोधः भ्रमात्मकः भवति यह सहृदये भावना विशेष रूप दोषवशात् जन्यते। यद्यपि सहृदयस्य आत्मनि शकुन्तला विषया रतिः नास्ति तथापि तस्याः बोधः भवति। भ्रमात्मके ज्ञाने तत्र विषय सद्भावः अपेक्षितः न भवति। एवं न्याय सरणिम आश्रित्य चतुर्थं मतं प्रारब्धं वर्तते। एतावत् यावत् विचारितं न हि अयं लौकिकः साक्षात्कारः रत्यादेः येन अवश्यं विषय सद्भावः अपेक्षणीयः स्यात्। लौकिके साक्षात्कारे विषयस्य सत्ता अपेक्षिता भवति। अयं न लौकिकः साक्षात्कारः अपितु भ्रमः इति पूर्वं विचारितम्। इदानीं पुनः एका शंका भवति यत् क्वचित् व्यवहारः भवति रसास्वादः काव्यात् भवति। आस्वाद शब्दः अत्र बोधस्यैव ज्ञानस्यैव वाचकः वर्तते। किंतु अस्मिन् चतुर्थे मते रसपदेन बोधः एव गृहीतः। तर्हि रसास्वादः इत्यस्य कः अर्थः वर्तते इति प्रश्नः भवति। तर्हि अस्य उत्तरं दातुं शक्यते यत् रसः एव आस्वादः। अत्र यदि षष्ठी तत्पुरुषा स्वीक्रियते रसस्य आस्वादः
तर्हि रसविषयकः आस्वादः रसविषयकः बोधः इति अर्थः भवति। तर्हि तु अत्र आस्वादात् रसस्य भेदः सिद्ध्यति। यथा घटरूप विषयः भिन्नः तस्य बोधः ततः भिन्नं भवति, बोधः ततः भिन्नः भवति, ज्ञानं भिन्नं भवति। तर्हि रसस्य आस्वादः इति व्यवहारः कर्तुं कथं शक्यते, यतो हि रसास्वादयोः भेदः नास्ति। तर्हि अत्र समाधानं पंडितराजेन उच्यते। रसस्य आस्वादः इति व्यवहारः यः वर्तते स लाक्षणिकः वर्तते। अत्र रसशब्देन रत्यादि भावः ग्राह्यः। यद्यपि रसशब्दस्य मुख्यार्थः वर्तते रत्यादेः आस्वादः, रत्यादेः बोधः, तो रत्यादि बोधः एव रसपदार्थः अस्ति, यः स रसशब्दस्य मुख्यार्थः अस्ति। किंतु रसस्य आस्वादः इति यदा उच्यते, रसविषयकः आस्वादः इति उच्यते, तर्हि रसशब्दस्य रत्यादि बोधरूपः मुख्यार्थः बाधितः भवति। अतः लक्षणया अत्र रसशब्देन रसपदार्थ घटकः यः वर्तते रत्यादिः, स रत्यादिः एव लक्षणया ग्राह्यः। तर्हि रसस्य आस्वादः इत्यस्य लक्षणाजन्यः अर्थः भविष्यति रत्यादि स्थायी विषयकः आस्वादः, रत्यादि स्थायी विषयकः बोधः, रत्यादि स्थायी विषयकं ज्ञानं वा इति वक्तुं शक्यते। अग्रिमा पंक्तिः अस्ति आस्वादनस्य रसविषयकत्व व्यवहारः तु रत्यादि विषयकत्वालंबनः। आस्वादः यः वर्तते, बोधः यः वर्तते, तत्र व्यवहारः भवति रसविषयकः अयम् आस्वादः। तर्हि रसविषयकत्व व्यवहारः यः तत्र भवति, तत्र रत्यादि विषयकत्वेन स व्यवहारः उपपादनीयः। तो रत्यादि विषयकत्वं वर्तते आलंबनम यस्य ईदृशः रसविषयकत्व व्यवहारः भवति। अर्थात रसस्य आस्वादः रसविषयः अयं वर्तते आस्वादः इति यः व्यवहारः वर्तते इति यत् वाक्यं वर्तते तत्र रसशब्दः लक्षणया रत्यादि भावस्य बोधकः। अतः रत्यादि विषयकः आस्वादः स अस्ति। तर्हि रत्यादि विषयकत्वेन रसस्य आस्वादः इति व्यवहारः भवति। बोधस्य विषयः हि रत्यादिः भवति।
परेतु इति प्रारब्धं तर्हि उक्तम आस्वादनस्य रसविषयकत्व व्यवहारः तु रत्यादि विषयकत्वालंबनः इति अपि वदन्ति। तो अन्ये चतुर्थमतावलंबिनः न्याय दर्शनानुसारिणः ये केचन आचार्याः ते आचार्याः एवं प्रतिपादयन्ति। शकुंतलादि विषयक रत्यादिमान दुष्यंतोहम इति सहृदये यह बोधः जायते स बोधः एव रसशब्देन उच्यते। अयं बोधः भ्रमात्मकः भवति। इत्थं चतुर्थमते रत्यादि बोधः तादृशः रत्यादि बोधः रसः उच्यते। अस्मिन् बोधे रत्यादिः विषयः भवति। अस्मिन् बोधे रत्यादि विषयकत्वम् अस्ति। रत्यादि निष्ठ विषयता निरूपित विषयित्वं बोधे वर्तते। रत्यादि विषयकत्वं बोधे वर्तते तो बोधः अस्ति रस पदार्थः। अतः लक्षणया रसस्य बोधः रसस्य आस्वादः काव्यात् भवति। एतादृशः व्यवहारः भवति इत्यपि वदन्ति। इत्थं बोधः रसः वर्तते। अग्रिमः ग्रन्थः यः वर्तते स बोधस्य त्रीन् प्रकारान् प्रदर्शयति। बोधे सहृदयः अपि सहृदयस्य आत्मा अपि विषयः भवति। दुष्यन्तः अपि विषयः भवति। एवं शकुन्तलादि विषया या रतिः वर्तते सा रतिः अपि विषयः भवति। एवं बोधस्य अत्र मुख्य रूपेण चत्वारः विषयाः इति वक्तुं शक्यते। शकुन्तलादि विषया रतिः इति एकः विषयः। दुष्यन्तः इति अपरः विषयः। सहृदयः इति अपरः विषयः। तत्र शकुन्तलादिः अपि यदि विषयकत्वेन आश्रीयते तर्हि चत्वारः विषयाः भवन्ति। यदि शकुन्तलादिः विषयत्वेन न विवक्षितः भवति तदा शकुन्तलादि विषया रतिः एकः विषयः। दुष्यन्तः अपरः विषयः। एवं च सहृदयः यः वर्तते सहृदयस्य आत्मा यः वर्तते सः तृतीयः विषयः भवति। अनयोः येषु विषयेषु येषु त्रिषु विषयेषु कः विषयः विशेषणं कश्च विशेष्यः इति विशेष्य विशेषण भावस्य
नियामकः कश्चन तथा नास्ति। अतः विशेष्य विशेषण भावस्य परिवर्तनेन व्यत्यासेन वैपरीत्येन त्रिधा बोधः भवति। तत्र प्रथमः बोधः द्वितीयः बोधः तृतीयः बोधश्च एवं प्रतिपादितः। अग्रिमः ग्रन्थः वर्तते एतैश्च एतैः आचार्यैः। ये आचार्याः व्यंजना व्यापारं न स्वीकुर्वन्ति अनिर्वचनीय ख्यातिमपि ये न स्वीकुर्वन्ति, अर्थात अन्यथा ख्यातिम ये स्वीकुर्वन्ति, तैः आचार्यैः स्वात्मनि दुष्यन्तत्व धर्मितावच्छेदक शकुन्तलादि विषयक रति वैशिष्ट्यावगाही इति एकः बोधः। स्वात्मत्व विशिष्टे शकुन्तलादि विषयक रति विशिष्ट दुष्यंत तादात्म्यावगाही इति द्वितीयः बोधः। एवं स्वात्मत्व विशिष्टे दुष्यंतत्व शकुन्तला विषयक रत्योः वैशिष्ट्यावगाही इति तृतीयः वा इति त्रिविधोऽपि बोधः रसपदार्थतया अभ्युपेयः। एते ये आचार्याः सन्ति तैः आचार्यैः त्रिविधः यः बोधः वर्तते स त्रिविधोऽपि बोधः रसपदार्थतया वक्तुं शक्यते। अर्थात त्रिविधोऽपि बोधः रस शब्देन वक्तुं शक्यते। तत्र प्रथमः बोधः वर्तते स्वात्मनि दुष्यंतत्व धर्मितावच्छेदक शकुन्तलादि विषयक रति वैशिष्ट्यावगाही इति। अत्र धर्मिता शब्दस्य प्रयोगः वर्तते। धर्मी कः तो यद्यपि आपाततः वक्तुं शक्यते यत् यत्र धर्मः भवति स धर्मी। घटः यदि भूतले वर्तते संयोगेन तर्हि घटः धर्मः अस्ति, भूतलं धर्मी अस्ति। अत्र धर्मी यः भवति तत्र धर्मिता नामकः पदार्थः स्वीकृतः वर्तते। यथा कारणे कारणता लक्ष्ये लक्ष्यता तथैव धर्मिणी धर्मिता भवति। तर्हि धर्मिता काय अस्ति तर्हि स्वीकृतं वर्तते सावच्छिन्ना विशेष्यता धर्मिता उच्यते। अर्थात केनचित् धर्मेण अवच्छिन्नः विशिष्टः यः विशेष्यः भवति स एव धर्मी उच्यते। एवं तत्र गता विशेष्यता या भवति सा एव धर्मिता उच्यते। यथा उच्यते घटवद भूतलम,
अत्र घटः विशेषणम् अस्ति। अतः घटः अस्ति प्रकारः, घटे वर्तते प्रकारता। तर्हि घटनिष्ठा या प्रकारता वर्तते तया निरूपिता विशेष्यता भूतले अस्ति। घटवद् भूतलम् इत्यत्र भूतलं विशेष्यं वर्तते, अतः विशेष्यता अस्ति। घटनिष्ठ प्रकारता निरूपिता विशेष्यता भूतले वर्तते। तत्र भूतले या विशेष्यता अस्ति तस्याः अवच्छेदकः धर्मः तत्र भूतलत्वं वर्तते। अतः घटनिष्ठ प्रकारता निरूपिता भूतलनिष्ठा विशेष्यता भूतलत्व धर्मावच्छिन्ना अस्ति। अतः सावच्छिन्ना केनचित् धर्मेण यवच्छिन्ना विशेष्यता अस्ति, अतः सा धर्मिता उच्यते। घटः तत्र भूतलं तत्र धर्मी उच्यते। एवमेव नीलः घटः, अत्र नीलः प्रकारः अस्ति। तो नीलनिष्ठा या प्रकारता तया निरूपिता घटनिष्ठा या वर्तते विशेष्यता, सा विशेष्यता घटत्व धर्मेण अवच्छिन्ना वर्तते। अतः सावच्छिन्ना विशेष्यता धर्मिता अस्ति। किंतु यदि केवलं घटः इति ज्ञानं भवति, तत्र घट शब्देन घटत्वं घटश्च उपस्थितं भवति। तत्र घटत्वम् अपि तत्र प्रकारः अस्ति। घटपद जन्याया उपस्थितिः वर्तते, तस्याम् उपस्थितौ ज्ञाने प्रकारः घटत्वं वर्तते। घटः विशिष्य भवति। तत्रापि घटत्वे वर्तते प्रकारता। तर्हि घटत्वनिष्ठ प्रकारता निरूपिता घटे विशेष्यता वर्तते, किंतु सा विशेष्यता धर्मिता वक्तुं न शक्यते। यतः घटत्वनिष्ठ प्रकारता निरूपिता या वर्तते विशेष्यता तस्याः अवच्छेदकं घटत्वातिरिक्तं किमपि नास्ति। निरवच्छिन्ना सा विशेष्यता वर्तते। एवं विशेष्यता काचन निरवच्छिन्ना काचन च सावच्छिन्ना भवति। तो सावच्छिन्ना विशेष्यता या वर्तते सा धर्मिता उच्यते। सावच्छिन्नः विशेष्यः धर्मी इति वक्तुं शक्यते एतादृशे प्रसंगे। अत्र प्रथमबोधः यः प्रदर्शितः तत्र वाक्यं वर्तते स्वात्मनि दुष्यन्तत्वधर्मितावच्छेदक शकुन्तलादि विषयक रति वैशिष्ट्यावगाहि। अत्र अवगाहि पदस्य अवगाहन शब्दस्य अर्थः विषयः वर्तते। सहृदयः काव्यं पठति,
तदनंतरम शकुंतलादि विषयक रति विशिष्टम दुष्यंतम जानाति एवं दुष्यंतस्य भावनया तो भावना विषात सहृदयः आत्मानं दुष्यंतं पूर्वं मनुते अहम दुष्यंतः इति पूर्वं सस्वीकरोति। तदनंतरं ज्ञानं भवति दुष्यंतोऽहं शकुंतला विषयकरतिमान् अहम दुष्यंतः शकुंतला विषयकरतिमान् अस्मि इति बोधः भवति। अत्र बोधे अहम पद बोध्यः यह वर्तते सहृदयः सहृदयात्मा तत्र अहम दुष्यंतः इति बोधः यह वर्तते तो दुष्यंतः तत्र अहम पदार्थे अभेद संबंधेन तादात्म्येन विशेषणं भवति। तर्हि सहृदयात्मनि स्वात्मत्वं वर्तते तो स्वात्मत्व धर्मावच्छिन्नः अस्ति सहृदयात्मा। अहम इति दुष्यंतः इति विशेषणं वर्तते तत्र सहृदयात्मनि दुष्यंतत्वम् अपि भाषते। तर्हि धर्मी यः वर्तते सहृदयात्मा सहृदयः तत्र धर्मिता भवति तस्याः धर्मितायाः अवच्छेदकं दुष्यंतत्वं तत्र भवति। यतो हि सहृदयः आत्मानं दुष्यंता भिन्नं मनुते। अतः धर्मितावच्छ सहृदयः यः वर्तते स तु दुष्यन्तः निष्पन्नः भ्रमवशात् आत्मानं दुष्यन्तं मनुते। तर्हि बोधः य भवति शकुंतला विषयकरतिमान् दुष्यन्तः अहम् इति बोधः भवति। तत्र शकुंतला विषयक रति या वर्तते तत्र प्रकारता भवति। शकुंतला विषया रतिः विशेषणं भवति। तन्निष्ठा या वर्तते प्रकारता तया निरूपिता विशेष्यता दुष्यंता भिन्ने सहृदये भवति। अतः तत्र या धर्मिता वर्तते तस्याः अवच्छेदकम् अत्र दुष्यंतत्वं भवति। सहृदयात्मत्वस्य तु भानमेव न भवति। अतः धर्मितावच्छेदकम् धर्मितायाः
अवच्छेदकम दुष्यंतत्वम यत्र भवति। इदानीं पंक्तेः अर्थः कर्तव्यः स्वात्मनि स्वशब्देन सहृदयः ग्राह्यः। तर्हि सहृदयात्मनि दुष्यंतत्व धर्मितावच्छेदक अत्र बहुव्रीहि समासः कर्तव्यः। दुष्यंतत्वं धर्मितावच्छेदकम् अस्ति यस्याः सा दुष्यंतत्व धर्मितावच्छेदिका या वर्तते शकुंतलादि विषया रतिः। शकुंतलादि विषयः यस्याः सा या वर्तते रतिः। तद्दुष्यंतत्वं धर्मितावच्छेदकम् अस्ति यस्याः एतादृशी या वर्तते शकुंतलादि विषया रतिः। तस्याः रतेः वैशिष्ट्यं संबंधम यह अवगाहते विषयीकरोति स बोधः रसः उच्यते। वैशिष्ट्यावगाही इति विशेषणम् अस्ति। अग्रे वर्तते बोधः त्रिविधोऽपि बोधः बोधः। तर्हि प्रथमः बोधः अत्र अस्ति। अस्य बोधस्य आकारः भविष्यति दुष्यन्तोऽहं शकुन्तला विषयकरति मान्। एवं अत्र सहृदयात्मनि पूर्वं दुष्यन्तत्वस्य भानं भवति। तदनन्तरं दुष्यन्तत्व विशिष्टे आत्मनि रति संबंधस्य ज्ञानं भवति। इत्थं सहृदयात्मनि दुष्यंतत्व विशिष्टे सहृदयात्मनि रतेः वैशिष्ट्यस्य संबंधस्य ज्ञानं यत् वर्तते तदेवास्ति रसः। एवं अत्र प्रथमः बोधः अयं जातः दुष्यन्तोऽहं शकुन्तला विषयकरतिमान् इति बोधः। अत्र मूले वैशिष्ट्यम् उक्तं कि रतेः वैशिष्ट्यं स्वात्मनि इदं ज्ञानम् अवगाहते रतेः वैशिष्ट्यं विषयीकरोति। तो वैशिष्ट्य शब्दस्य अर्थः संबंधः यदा उच्यते दुष्यन्तोऽहं शकुन्तला विषयकरतिमान् तर्हि रतिमान् इति मतुप प्रत्ययः यदुच्यते तेन मतुपा रतेः संबंधः बोध्यते। यतो हि न्यायादि मते एवं च मतुप प्रत्ययेन यत्र तद्धितेन मतुप प्रत्ययेन रतेः संबंधः बोधितः।
तो मतुबर्थः यः वर्तते स एव वैशिष्ट्य शब्देन अत्र विवृतः। इत्थं प्रथम बोधे आत्मनि सहृदयस्य आत्मनि पूर्वं दुष्यन्तत्वं भाति तर्हि दुष्यन्तत्व विशिष्टे अर्थात दुष्यन्ताभिन्ने सहृदयात्मनि शकुन्तला विषयकरतेः ज्ञानं भवति। इत्थं शकुन्तला विषयकया रतिः वर्तते तद्गताया वर्तते प्रकारता। तया निरूपिता विशेष्यता दुष्यन्ताभिन्ने आत्मनि भवति। दुष्यन्तत्व विशिष्टे आत्मनि भवति। दुष्यन्ताभिन्नः यः वर्तते सहृदयः, दुष्यन्तत्व विशिष्टः यः वर्तते सहृदयः, तस्मिन्नेव शकुन्तलादि विषयक रतिनिष्ठया प्रकारतया निरूपिता विशेष्यता भवति। एवं अत्र शकुन्तला विषयक रतिः विशेषणं भवति। कुत्र विशेषणं भवति? तो दुष्यन्तत्व विशिष्टे सहृदये। यह सहृदयः पूर्वमेव दुष्यन्तेन अभिन्नः संपन्नः वर्तते, दुष्यन्तेन तादात्म्यम् आपन्नः वर्तते इति प्रथमः बोधः भवति। तदेव उक्तम एतैश्च रसपदार्थतया त्रिविधोऽपि बोधः अभ्युपेयः। तत्र प्रथमः बोधः वर्तते स्वात् अत्र वाच्यः। एवं प्रथमः बोधः दुष्यन्तोऽहं शकुन्तला विषयक रतिमान् इति। पुनः विशेष्य विशेषण भावस्यैव व्यत्यासः क्रियते। अग्रिमः अस्ति बोधाकारः स्वात्मत्व विशिष्टे सहृदयत्व विशिष्टे अर्थात सहृदये शकुन्तलादि विषयक रति विशिष्ट दुष्यंत तादात्म्यावगाही। अत्र बोधस्य आकारः भविष्यति अहं शकुन्तला विषयक रति मद दुष्यंता भिन्नः। शकुन्तला विषयिका या वर्तते रतिः तया रत्या विशिष्टः यः वर्तते दुष्यन्तः स दुष्यन्तः अहमस्मि। अहम दुष्यन्तेन अभिन्नः अस्मि, दुष्यन्तेन तादात्म्यं प्राप्तः अस्मि। तो कीदृशेन दुष्यन्तेन? यस्मिन् दुष्यन्ते शकुन्तलां प्रति रतिः अस्ति। तो शकुन्तलादि विषयक रतिमान यह दुष्यन्तः
तेन दुष्यन्तेन अहम अभिन्नः इति द्वितीयः बोधः भवति। अत्र किं भवति? विशेष्यता भवति सहृदय मात्रे, स्वात्मत्व विशिष्टे, अर्थात सहृदयात्मा यह वर्तते स एव विशेष्यः अस्ति। तत्र विशेष्यतावच्छेदकं स्वात्मत्वं भवति। सहृदयात्मा विशेष्यः अस्ति, तत्र अभेद संबंधेन विशेषणं भवति दुष्यन्तः। दुष्यन्ते च विशेषणं भवति रतिः। रतिः या समवायेन दुष्यन्ते तिष्ठति दुष्यन्तात्मनि, सा समवायेन विशेषणं भवति। इत्थम् अत्र शकुन्तलादि विषया रतिः दुष्यन्ते विशेषणं भवति, दुष्यन्तश्च सहृदये विशेषणं भवति। इत्थम् शकुन्तलादि विषयक रतिनिष्ठाया वर्तते प्रकारता, तया निरूपिता विशेष्यता दुष्यन्ते अस्ति। तस्मिन् दुष्यन्ते विशेष्यतापि वर्तते एवं प्रकारतापि वर्तते, यतो हि दुष्यन्तः अभेदेन संबंधेन अहम पदार्थे सहृदये विशेषणं भवति। तर्हि दुष्यन्ते शकुन्तलादि निष्ठ प्रकारतया निरूपिता विशेष्यतापि अस्ति, एवं च तत्र प्रकारतापि अस्ति। तो विशेष्यतायाः प्रकारतायाश्च अधिकरणम् आधारः दुष्यन्तः एव वर्तते। अतः न्यायमते मतान्तरं वर्तते, तत्र समानाधिकरण विशेष्यता प्रकारतयोः अभेदः स्वीक्रियते। तर्हि विशेष्यता भिन्ना या प्रकारता वर्तते, अन्यमते अवच्छेद्य अवच्छेदक भाव स्वीक्रियते। तर्हि विशेष्यत्वावच्छिन्ना प्रकारता वर्तते। अस्तु, अत्र एतदेव ज्ञातव्यम्। अस्मिन् बोधे शकुन्तला विषयक रतिः दुष्यन्ते विशेषणं भवति, दुष्यन्तश्च सहृदयात्मनि विशेषणं भवति। अतः बोधस्य आकारः भवति शकुन्तला विषयक रतिमद दुष्यन्ताभिन्नः अहम्। अत्र मुख्य विशेष्यता सहृदयात्मनि भवति। यह सहृदयात्मा आत्मत्व विशिष्टः वर्तते। आत्मनि आत्मत्व धर्मः भवति। तो स्वशब्देन सहृदयः ग्राह्यः। तो स्वात्मत्व विशिष्टे सहृदयात्मत्व विशिष्टे अर्थात सहृदयात्मनि, सहृदयस्य आत्मनि शकुन्तलादि विषयक रतिः शकुन्तलादि वर्तते विषयः यस्याः। एतादृशी या वर्तते
शकुंतलादि विषयका रति तया रत्या विशिष्टः समवायेन विशिष्टः यः अस्ति दुष्यन्तः तस्य दुष्यन्तस्य तादात्म्यम् अभेदं यह बोधः अवगाहते विषयीकरोति स द्वितीयः बोधः यः वर्तते सोपि रसपदार्थत्वेन स्वीकर्तुं शक्यते। प्रथमे बोधे किं यासीत् दुष्यन्तः अभेद संबंधेन तादात्म्येन सहृदयात्मनि विशेषणीभूतः। तो दुष्यन्ता भिन्ने एव सहृदयात्मनि विशेष्यतायासीत्। रतौ तु विशेषणता एव प्रकारता एव आसीत्। मध्ये तृतीयः पदार्थः कश्चन न आसीत्। दुष्यन्ता भिन्नः सहृदयः एव विशेष्यः। किंतु अत्र शकुंतलादि विषयक रतिः अस्ति, तस्य विशेष्यः दुष्यन्तः। एवं दुष्यन्तस्य पुनः वैशिष्ट्यं प्रतीयते सहृदयात्मनि। तो सहृदयात्मा यः वर्तते स मुख्य विशेष्यः। दुष्यन्तोपि यत्र दुष्यन्तः यत्र रतेः विशेष्यत्वेन प्रतीयते। पदार्थाः ते एव सन्ति त्रयः, किन्तु विशेष्य विशेषण भावस्य व्यत्यासः भवति। तर्हि अयं वर्तते द्वितीयः बोधः सोऽपि रसः। पुनः तृतीयः बोधः उच्यते सोऽपि रसपदार्थतया अवगन्तुं शक्यः। तृतीय बोधस्य आकारः भविष्यति अहं दुष्यन्तः शकुंतलादि विषयक रतिमान् च अहं पदार्थः सहृदयः। उद्देश्यः वर्तते, उद्देश्यता तत्र अस्ति। तत्र दुष्यन्तत्वम् अपि विधेयत्वेन भासते। एवं शकुंतलादि विषयक रतिः अपि विधेयत्वेन भासते। अस्मिन् बोधे सहृदयस्य आत्मनि पृथक पृथक रूपेण दुष्यन्तः अपि विशेषणम् एवं शकुंतलादि विषयक रतिः अपि विशेषणं भवति। दुष्यंत शकुंतला रत्योः मध्ये विशेष्य विशेषण भावः न प्रतीयते यथा द्वितीय बोधे दुष्यंत शकुंतला रत्योः विशेष्य विशेषण भावः प्रतीतः भवति। एवं सहृदयात्मनि दुष्यन्तः शकुंतला विषया तद्रतिश्च प्रकारत्वेनैव भाषते। इत्थं सहृदयात्मनि या विशेष्यता वर्तते सा विशेष्यता शकुंतला विषयक रतिनिष्ठ प्रकारता निरूपिता अपि अस्ति विशेष्यता। एवं च दुष्यंत निष्ठ प्रकारता निरूपिता अपि विशेष्यता सहृदयात्मनि भवति।
एकस्मिन् द्वयम् एकस्मिन्नेव अधिकरणे द्वौ पदार्थौ भवतः इति रीत्या अयं बोधः स्वीकृतः एकस्मिन्नेव सहृदयात्मनि शकुन्तला विषया रतिः प्रकारत्वेन भाषते एवं च दुष्यन्तोऽपि अभेदेन प्रकारत्वेन भाषते इति तृतीयः बोधः वर्तते। मध्यः यः बोधः अस्ति द्वितीयः इदं विशिष्ट वैशिष्ट्य ज्ञानम् उच्यते। केनचित् पदार्थेन विशिष्टः भवति कश्चित् पदार्थः तस्य पदार्थस्य वैशिष्ट्यं संबंधः अन्यस्मिन् पदार्थे प्रतीयते। यथा उच्यते यत् पटावृत घटवत् भूतलम्, पटेन वस्त्रेण आवृतः यः वर्तते आच्छादितः घटः तद्वत् भूतलम्। अत्र पटः यः वर्तते स संयोगेन घटे विशेषणं वर्तते। एवं पटेन विशिष्टः यः वर्तते घटः तस्य घटस्य वैशिष्ट्यस्य ज्ञानं भूतले भवति। तो विशिष्टस्य केनचित् संबद्धस्य अन्यत्र यः संबंधः भवति प्रतीयते स विशिष्ट वैशिष्ट्यावगाही विशिष्ट वैशिष्ट्य विषयकः बोधः उच्यते। संबद्धस्य संबंधः यत्र प्रतीयते। एवं द्वितीये बोधे शकुन्तलादिरत्या विशिष्टा भवति दुष्यन्तः, तस्य दुष्यन्तस्य संबंधः अभेद संबंधः तादात्म्यम् उक्तं मूले तत्र प्रतीयते। किंतु तृतीये बोधे विशिष्ट वैशिष्ट्यावगाही ज्ञानं नास्ति। एवं प्रथमेपि बोधे विशिष्ट वैशिष्ट्यावगाही ज्ञानं नास्ति। यतो हि दुष्यन्ता भिन्ने सहृदयात्मनि केवलायाः शकुन्तला विषयकरतेः वैशिष्ट्यं प्रतीयते। इत्थं यह बोधः रस पदार्थ रूपेण स्वीकृतः वर्तते स बोधः त्रिविधः वर्तते। तत्र मुख्य रूपेण त्रयः एव विषयाः सन्ति। रत्यादि स्थायी भावः, रत्यादि स्थायी भावस्य आश्रयः यः नायकादि भवति स दुष्यन्तादिः एवं च सहृदयः। तो एते त्रयः विषयाः सन्ति। अत्र सहृदयः यः भवति स त्रिषु बोधेषु अपि विशेष्यः एव भवति। तत्र विशेष्यता एव भवति। तत्र तु कश्चन न संशयः। किन्तु मध्यवर्तिनौ यौ स्तः शकुन्तला विषयक रति दुष्यंत रूपौ पदार्थौ तयोः मध्येपि विशेष विशेषण भाव कल्पनीयः द्वितीय बोधे। प्रथम बोधे तो पूर्वं दुष्यन्तस्य सहृदयस्य च विशेष्य विशेषण भाव कल्पनीयः। अतः दुष्यन्तेन अभिन्नः यः जातः सहृदयः
तत्र रतेः वैशिष्ट्यस्य ज्ञानं भवति। तदेव उक्तं स्वात्मत्व विशिष्टे सहृदयात्म विशिष्टे सहृदयात्मनि दुष्यन्तत्वस्य एवं च शकुन्तलादि विषयकरत्योश्च वैशिष्ट्यं संबंधम यः अवगाहते स बोधः वा त्रिविधोऽपि बोधः रसपदार्थतया अभ्युपेयः। अस्मिन् बोधे अयमेव पदार्थः विशेषणं मध्ये प्रतीयमानः पदार्थः रतिरूपः पदार्थः नायकरूपः पदार्थः तो अनयोः एव मध्ये विशेष विशेषणं भावः विशेष विशेषण भावः अथवा अनयोः द्वयोः सहृदयात्मनि एव विशेष विशेषण भावः अथवा पूर्वं दुष्यन्तस्य सहृदयेन विशेष विशेषण भावः इति नियामकः कश्चन नास्ति। अतः त्रिविधोऽपि बोधः रसपदार्थतया अभ्युपेयः। अत्र सर्वत्र दुष्यन्तोऽपि विशेषणं विशेषणभूतः किन्तु रतिस्तु सर्वदा विशेषणीभूता वर्तते। प्रथमः बोधः भवेत् द्वितीयः अथवा तृतीयः बोधः। दुष्यंत पदार्थे तो द्वितीय बोधे विशेष्यतापि भवति किन्तु शकुन्तला विषयकरतौ प्रकारता एव विशेषणता एव भवति। एवं च सहृदयात्मनि विशेष्यतैव भवति। सहृदयः न जानीयात् तावत् तत्र सहृदये तादृशी भावना उत्पत्तुं न शक्नोति। अतः शकुन्तलादि विषयक रतिः या वर्तते विशेषणं तस्य ज्ञानम् अपेक्षितम्। काव्ये तु शब्दाः भवन्ति, शब्दैः विभावानुभाव व्यभिचारिणः प्रतिपाद्यन्ते बोध्यन्ते। तर्हि विभावानुभाव व्यभिचारिभिः दुष्यन्तादिगतायाः रतेः ज्ञानं केन व्यापारेण भवेत्? एते तु व्यंजना व्यापारं न स्वीकुर्वन्ति। तर्हि केन व्यापारेण भवेत्? तदर्थम अग्रिमा पंक्तिः अस्ति विशेषणस्य ज्ञानं रत्यादि रूपस्य विशेषणस्य ज्ञानं अनुमानेन भवति। तत्र नाटकं यदि वर्तते तर्हि सीता शकुन्तला या नटी वर्तते सा चेष्टां करोति, भुज कटाक्षक्षेपादीन् करोति, कटाक्षं करोति, हस्तम् उत्थापयति, रोमांचं प्रदर्शयति। एवं नटरूपे दुष्यन्तेऽपि रोमांचादयः अनुभावाः जायन्ते। शकुन्तलायाः रोमांचादयः कटाक्षादयस्तु दुष्यन्तनिष्ठरतेः उद्दीपकाः भवन्ति। तो उद्दीपन विभावः एवं आलम्बन विभावः तत्र भवति। तदनन्तरं रतिः यदा जायते
दुष्यन्ते, तो रतेः कार्यं भवति चेष्टा। शकुन्तलां दृष्ट्वा दुष्यन्तः यदि तां प्रति कटाक्षादि करोति तर्हि कटाक्षादि रूपया चेष्टया अनुमानेन ज्ञायते। कटाक्षादि चेष्टाः लिंगानि भवन्ति, अर्थात पर्वते बहनी ज्ञाने यथा धूमं लिंगं भवति तथैव चेष्टादयः लिंगानि भवन्ति। तो अयं दुष्यन्तः शकुन्तला विषयक रतिमान तदुद्देश्यक कटाक्षादि चेष्टावत्वात् अयं दुष्यन्तः शकुन्तलां अस्य दुष्यन्तस्य शकुन्तलां प्रति रतिः अस्ति, यतः तां प्रति कटाक्षादि चेष्टां करोति। रतेः एव कार्याणि कटाक्षादीनि भवन्ति। तो सहृदयेन अनुमानेन एव चेष्टादि लिंग के न अनुमानेन विशेषणी भूता जो या रतिः वर्तते, रत्यादि स्थायी भाव अस्ति, तस्य प्रतीति भवति। तदेव अग्रे उक्तम तत्र रतेः विशेषणी भूतायाः शब्दात् अप्रतीतत्वात्। विशेषणी भूता या वर्तते रतिः सा तु शब्दात् न प्रतीयते, यतो हि शब्दे व्यंजना व्यापारः न स्वीकृता। व्यंजनायाश्च तत्प्रत्यायिकायाः तस्याः रतेः प्रत्यायिकायाः बोधिकायाः व्यंजनायाश्च अनभ्युपगमात् अस्वीकारात् चेष्टादिलिंगकम् आदौ प्रारंभे भावना विशेष दोष रूपात् प्राक् विशेषण ज्ञानार्थम विशेषणस्य रत्यादेः ज्ञानार्थम अनुमानम अभ्युपेयम्। एवं अनुमानेन रत्यादीनां ज्ञानं भवति, तदनन्तरं भावनावशात् ते आत्मानं विस्मरन्ति सहृदयाः, आत्मानं दुष्यन्तं मन्वते। अतः तत्र शकुन्तला विषयक रते अपि प्रतीति भवति। एवं तृतीये मते रत्यादि भावः न रसः अपितु रत्यादेः एतादृशः त्रिविधोऽपि बोधः रसः इति रसगंगाधरे रस विषयकं चतुर्थं मतम वर्तते।